ओं गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वागीसाद्यासु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं कोष्पदीकृतवारासिं असकीकृतराक्षसं रामायण महामाला रत्नं वन्दे नीलात्मजम् अंजनानन्दनं वीरं जानकी शोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। वैदेही सहितं सुरुद्रमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं नमोऽस्तु रामाय सलक्ष्मणाय देव्ये च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। ओं श्री सीतारामाभ्यां नमः। श्री गुरुभ्यो नमः। हरिः ओं। तां तु रामकथां श्रुत्वा वैदेही वानरर्षभात् उवाच वचनं सान्त्वम् इदं मधुरया गिरा क्व ते रामेण संसर्गः कथं जानासि लक्ष्मणं वानराणां नराणां च कथमासीत् समागतः यानि रामस्य लिङ्गानि लक्ष्मणस्य च वानरा तानि भूयः समाचक्ष्वा नमां शोकः समाविशेत् कीदृशं तस्य संस्थानं रूपं रामस्य कीदृशं कथमूरु कथं बाहु लक्ष्मणस्य च संसमे एवमुक्तस्तु वैदेह्या हनुमान् मारुतात्मजः ततो रामं यथा तत्त्वम् आख्यातुमुपचक्रमे जानन्ति बत दिष्ट्या मां वैदेही परिपृच्छसि भर्तुः कमलपत्राक्षि संस्थानं लक्ष्मणस्य च यानि रामस्य चिह्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षि वदतः शृणुतानि मे। रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे तेजसादित्यसङ्कासः क्षमया पृथिवी समः बृहस्पतिसमो बुद्ध्या यशसा वासवोपमः रक्षिता जीवलोकस्य स्वजनस्याभिरक्षिता रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः रामो भामिनि लोकस्य चातुर्वर्ण्यस्य रक्षिता मर्यादानां च लोकस्य कर्ता कारयिता च सः अर्चिष्मानर्चितोत्यर्थं ब्रह्मचर्यव्रते स्थितः साधूनामुपकारज्ञः प्रचारज्ञश्च कर्मणां राजविद्या विनीतश्च ब्राह्मणानामुपासिता श्रुतवान् शीलसम्पन्नो विनीतश्च परन्तपः यजुर्वेदविनीतश्च वेदविद्भिः सुपूजितः धनुर्वेदे च वेदेषु वेदाङ्गेषु च निष्ठितः विपुलांसो महाबाहुः कम्बुग्रीवसुभाननः गूढजत्रुसुताम्राक्षो रामो देविजनैः श्रुतः दुन्दुभिस्वन निर्घोषः स्निग्धवर्णप्रतापवान् समः समविभक्ताङ्गो वर्णं श्यामं समाश्रितः त्रिस्थिरस्त्रिप्रलम्बश्च त्रिसमस्त्रिषु त्रिताम्रस्त्रिषु च स्निग्धो गम्भीरस्त्रिषु नित्यसः त्रिवलीवांश्च वनतः चतुर्व्यङ्गस्त्रिशीर्षवान् चतुष्कलश्चतुर्लेखः चतुष्किष्कुश्च समत्तमः चतुर्दश समद्वन्द्वः चतुर्दंष्ट्रचतुर्गतिः मोहोष्ट हनुनासश्च पञ्चस्निग्धोष्टवंशवान् दशपद्मो दशबृहत्
त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनुः त्रिभिर्व्याप्नोति राघवः सत्यधर्मपरः श्रीमान् संग्रहानुग्रहे रतः देशकालविभागज्ञः सर्वलोकप्रियं वदः सर्वलोकप्रियं वदः। भ्राता च तस्य द्वैमात्रः सौमित्रिरपराजितः अनुरागेण रूपेण गुणैश्चैव तथाविधः ससुवर्णच्च विश्रीमान् रामस्यामो महायशाः तावुभौ नरसार्धूलो त्वद्दर्शनसमुत्सुकौ विचिन्वन्तो महीं कृत्स्नाम् अस्माभिरभिसङ्गतौ त्वामेव मार्गमानौ तौ विचरन्तौ वसुन्धरां ददर्शतुः मृगपतिं पूर्वजेनावरोपितं ऋष्यमूकस्य पृष्ठे तु बहुपादपसङ्कुले भ्रातुर्भयार्तमासीनं सुग्रीवं प्रियदर्शनं वयन्तु हरिराजं तं सुग्रीवं सत्यसङ्गरं परिचर्यामहे राज्यात् पूर्वजेनावरोपितं ततस्तौ चेरवसनौ धनुः प्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यं देशमुपागतौ सतौ दृष्ट्वा नरव्याघो धन्विनौ वानरर्षभः अवप्लुतो गिरेस्तस्य शिखरं भयमोहितः ततस्य शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः तयोः समीपं मामेव प्रेषयामास सत्वरं तावहं पुरुषव्याघ्रो सुग्रीववचनात् प्रभु रूपलक्षणसम्पन्नो कृताञ्जलिरुपस्थितः तौ परिज्ञाततत्त्वार्धौ मया प्रीतिसमन्वितौ पृष्ठमारोप्यतं देशं प्रापितौ पुरुषर्षभौ निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तयोरन्योन्यसल्लापाद् भृशं प्रीतिरजायत ततस्तौ प्रीतिसम्पन्नौ हरीश्वरनरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया ततश्च सान्त्वयामास सुग्रीवं लक्ष्मणाग्रजः स्त्रीहेतोर्वालिना भ्राता निरस्तमुरुतेजसा ततस्त्वन्नासजं शोकं रामस्य क्लिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय न्यवेदयेत् सश्रुत्वा वानरेन्द्रस्तु लक्ष्मणेरेरितं वचः तदासीन्निष्प्रभोत्यर्धं ग्रहग्रस्त इवांशुमान् ततस्त्वग्रात्रशोभिनी रक्षसा ह्रियमाणया यान्याभरणजालानि पातितानि महीतले तानि सर्वाणि रामाय आनीय हरियूथपाः संहृषौ दर्शयामासुः गतिं तु न विदुस्तव तानि रामाय दत्तानि मयेवोपहृतानि च स्वनवन्त्यवकीर्णानि तस्मिन् विगतचेतसि तान्यङ्के दर्शनीयानि कृत्वा बहुविधं तव तेन देवप्रकाशेन देवेन परिदेवितं पश्य तस्तानि रुदतः ताम्यतश्च पुनः पुनः प्रदीपयन् दाशरथे तानि शोकहुताशनम् सहितञ्च चिरन्तेन दुःखार्तेन महात्मना ययापि विविधैर्वाक्यैः कृच्छादुत्स्थापितः पुनः तानि दृष्ट्वा महाबाहुः दर्शयित्वा मुहुर्मुहुः राघवः सह सौमित्रिः सुग्रीवे सन्नवेदयेत् सतवा दर्शनादार्ये राघवः परितप्यते महता ज्वलता नित्यम् अग्निनेवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकश्चिन्ता च राघवं तापयन्ति महात्मानम् अग्न्यगारमिवाग्नयः तवा दर्शनशोकेन राघवः प्रविचाल्यते महता भूमिकम्पेन महानिव निलोश्चयः काननानि सुरम्यानि नदीः प्रस्रवणानि च चरन्नरतिमाप्नोति त्वामपश्यन् नृपात्मजे सत्वां मनुजशार्दूलः क्षिप्रं प्राप्स्यति राघव समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितौ रामसुग्रीवौ उभावकुरुतां तदा समयं वालिनं हन्तुं तव चान्वेषणं तथा ततस्ताभ्यां कुमाराभ्यां वीराभ्यां स हरीश्वरः किष्किन्धां समुपागम्य वाली युद्धे निपातितः
ततो निहत्य तरसा रामो वालिनमाहवे सर्वरक्षा हरिसंघानां सुग्रीवमकरोत्पत्तिं रामसुग्रीवयोरैक्यं देव्येवं समजायत हनुमन्तं च मां विद्धि तयोर्धूतमिहागतम् स्वराज्यं प्राप्य सुग्रीवः समानीय हरीश्वरान् त्वदर्थं प्रेषयामास दिशो दश महाबलान् आदिष्टा वानरेन्द्रेण सुग्रीवेन महोजसा अध्रिराजप्रतीकासाः सर्वतः प्रस्थिता महीं ततस्ते मार्गमाना वै सुग्रीव वचनातुराः चरन्ति वसुधां कृत्स्नां वयमन्ये च वानराः अङ्गदो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलः त्रिभागबलसंवृतः तेषान्नो विप्रनष्टानां विन्ध्ये पर्वतसत्तमे वृषं शोकपरीतानाम् अहोरात्रगणागताः ते वयं कार्यनैरास्याद् कालस्यातिक्रमेण च भयाच्च कपिराजस्य प्राणां त्यक्तुं व्यवस्थिताः विचित्य वनदुर्गाणि गिरिप्रस्रवणानि च अनासाद्य पदं देव्याः प्राणां त्यक्तुं समुद्यताः ततस्तस्य गिरेर्मूर्ध्नि वयं प्रायमुपास्महे दृष्ट्वा प्रायोपविष्टांश्च सर्वान् वानरपुङ्गवान् वृषं शोकार्णवे मग्नः पर्यदेवयादङ्गदः तव नाशं च वैदेही वालिनश्च वधं तथा प्रायोपवेशमस्माकं मरणं च जटायुषः तेषां नः स्वामि सन्देशात् निरासानां मूर्षतां कार्यहेतोरिहायातः शकुनिर्वीर्यवान् महान् गृध्रराजस्य सोदर्यः सम्पातिर्नाम गृध्रराट् श्रुत्वा भ्रातृपदं कोपात् इदं वचनमब्रवीत् यवीयान् केन मे भ्राता हतः क्वच निपातितः एषदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः अङ्गदो कथयत्तस्य जनस्थाने महद्वधं रक्षसा भीमरूपेण त्वामुद्दिश्य यथा तथं जटायुषो वधं श्रुत्वा दुःखितः सोरुणात्मजः त्वां सशंस परारोहे वसन्ति रावणालये तस्य तद्वचनं श्रुत्वा सम्पादे प्रीतिवर्धनम् अङ्गदप्रमुखास्तूर्णं ततः सम्प्रस्थिता वयं विन्ध्यादुत्थाय सम्प्राप्याः सागरस्यान्तरमुत्तमम् त्वदर्शनकृतोत्साह हृष्टास्तुष्टाः प्लवङ्गमाः अङ्गदप्रमुखाः सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मुः पुनर्भीताः त्वद्दर्शनसमुत्सुकाः अथाहं हरिसैन्यस्य सागरं प्रेक्ष्यसीदतः यदधूय भयं तीव्रं योजनानां शतं प्लुतः लङ्कां चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टः त्वं च शोकपरिप्लुता एतत्ते सर्वमाख्यातं यथा वृत्तमनिन्दिते अभिभाषस्व मां देवी दूतो दासरथेरहं तं मां रामकृतोद्योगं त्वन्निमित्तमिहागतं सुग्रीवसचिवं देवी बुद्ध्यस्य पवनात्मजं कुशली तव काकुत्स्थः सर्वशस्त्रभृतां वरः गुरोराराधने युक्तो लक्ष्मणश्च सुलक्षणः तस्य वीर्यवतो देवी भर्तुस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह मये यमसहायेन चरता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गविजयेशिना दिष्ट्याहं हरिसैन्यानां त्वन्नाशमनुशोचताम् अपनेष्यामि सन्तापं तवाभिगमसंसनाद् दिष्ट्या हि मम न व्यर्थं देवि सागरलङ्घनम् शतयोजनविस्तीर्णः सागरो मकरालयः विक्रमश्लाघनीयेन प्राप्स्वाम्यहमिदं दिष्ट्या त्वद्दर्शनकृतं यशः राघवश्च महावीर्यः क्षिप्रं त्वामभिपत्स्यते सपुत्रबान्धवं हत्वा रावणं राक्षसाधिपं
మాల్యవాన్నామ వైదేహి గిరీనాముత్తమో గిరిః తతో గచ్చతి గోకర్ణం పర్వతం కేసరీ హరిః స చ దేవర్షిభిర్దిష్టః పితా మమ మహాకపిః తీర్థే నదీపతే పుణ్యే శంభసాదనముద్ధరత్ తస్యాహం హరిణక్షేత్రే జాతో వాతేన మైథిలి హనుమానితి విఖ్యాతో లోకే స్వేనైవ కర్మణా విశ్వాసార్థం తు వైదేహి భర్తురుక్తా మయా గుణాః అచిరాద్రాఘవో దేవి త్వామితో నయితా నఘే ఏవం విశ్వాసితా సీతా హేతుభిర్శోకకర్షితా ఉపపన్నైరభిజ్ఞానైః దూతం తమవగచ్చతి అతులం జగతా హర్షం ప్రహర్షేణ చ జానకి నేత్రాభ్యాం వక్రపక్ష్మాభ్యాం ముమోచానందజం జలం చారు తద్వదనం తస్యాః తామ్రశుక్లాయితే క్షణం అశోభత విశాలాక్ష్య రాహుముక్త ఇవోఢురాత్ హనుమంతం కపిం వ్యక్తం మన్యతే నాన్యథేతి సా అథోవాచ హనుమాంస్తాముత్తరం ప్రియదర్శనాత్ ఏతత్తే సర్వమాఖ్యాతం సమాశ్వసిః మైథిలీ కిం కరోమి కథం వా తే రోచతే ప్రతియామ్యహం హతే సురే సంయతి సంవసాదనే కపిప్రవీరేణ మహర్షిచోదనాత్ తతోస్మి వాయుప్రభవో హి మైథిలీ ప్రభావతస్తత్ప్రతి అశ్చ వానరః ఇత్యార్షే శ్రీమద్ రామాయణే వాల్మీకీయే ఆదికావ్యే సుందరకాండే పంచత్రింశः సర్గः ఏతత్ఫలం రామచంద్రార్పణమస్తు. స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహిం మహిషాః గోబ్రాహ్మణేభ్యः శుభమస్తు నిత్యం లోకాः సమస్తాः సుఖినో భవంతు. కాలే వర్షతు పర్జన్యః పృథివీ సస్యశాలినీ దేశోऽयं క్షోభరహితో బ్రాహ్మణాः సంతు నిర్భయాः అపుత్రా పుత్రిణः సంతు పుత్రిణः సంతు పౌత్రిణः ధనాः సధనాः సంతు జీవంతు చరతాం శతం చరితం రఘునాథస్య శతకోటి ప్రవిస్తరం ఏకైకమక్షరం ప్రోక్తం మహాపాతకనాశనం శృణ్వన్ రామాయణం భక్త్యా యః పాదం పదమేవ వా సయాతి బ్రహ్మణస్థానం బ్రహ్మణా పూజ్యతే సదా. రామాయ రామభద్రాయ రామచంద్రాయ వేధసే రఘునాథాయ నాథాయ సీతాయాః పతయే నమః. లాభస్తేషాం యస్తేషాం కుతస్తేషాం పరాభవః ఏషామిందీవరస్యా ముహూర్తయస్థో జనార్దనః. మంగళం కోసలేంద్రాయ మహనీయ గుణాబ్దయే చక్రవర్తితనూజాయ సార్వభౌమాయ మంగళం. విశ్వామిత్రాంతరంగాయ మిథిలా నగరీపతే భాగ్యానాం పరిపాకాయ భవ్యరూపాయ మంగళం. పితృభక్తాయ సతతం భ్రాతృభిः సహ సీతయా నందితాఖిల లోకాయ రామభద్రాయ మంగళం. యదక్షరపదభ్రష్టం మాత్రాహీనం యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవనారాయణ నమోऽస్తుతే. మంగళాశాసనపరైః మదాచార్య పురోగమైః సర్వైశ్చ పూర్వైరాచార్యైః సత్కృతాయాస్తు మంగళం. ఏతత్ఫలం రామచంద్రార్పణమస్తు. మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సర్వే జనా సుఖినో భవంతు.